अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्ली स्थिते विज्ञानभवने दिव्यांगजनानां शक्तीकरणाय ऐषमः राष्ट्रियपुरस्कारान् प्रदद्यात्। अनन्तरं राष्ट्रपतिः ओडिशानगरे अनेकेषु कार्यक्रमेषु सहभागितां समाचरेत्। प्रधानमंत्री नरेंद्र मोदी अद्य चंडीगढ़ स्थले आपराधिकं नवं विधित्रयं राष्ट्राय समर्पयेत्। सम्पूर्णे अपि देशे ऐषमः जुलाई मासस्य प्रथमे दिनाङ्के प्रवर्तितम् आसीत् एतत् नवं विधित्रयम्। संसदि अद्य गतिरोधावसान संभावना। द्वयोः सदनयोः प्रश्नकालावधौ अनेकेषु विषयेषु भवेत् चर्चा। तावत् अनेकानि महत्वपूर्णानि विधेयकानि अपि प्रस्तुतानि भवेयुः। विदेशवार्तायां बांग्लादेशे हिन्दुधर्मावलम्बिनः आलक्ष्य प्रवर्तमानम् अत्याचारं विरुध्य देशे आक्रोशः। अद्य दिल्ल्यां संयुक्तराष्ट्रकार्यालयात् बहिः विरोधप्रदर्शनं समाचरितं स्यात्। उत्तरप्रदेशस्यापि अनेकेषु स्थलेषु प्रदर्शनम्। क्रीडावार्तायां विश्व चतुरंग चैंपियनशिप इति प्रतियोगितायां डी गुकेश डिंगलिरेन इत्येतयोः मध्ये सप्तक्रमिका स्पर्धा अद्य। षट्चक्रेषु क्रीडनानन्तरं क्रीडकद्वयमपि समानाङ्के। तावत् 7.5 अङ्कानां समर्जकः भवेत् विश्वविजेता। इदानीं वार्ताः विस्तरेण। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य नवदिल्ली स्थिते विज्ञानभवने ऐषमः अन्ताराष्ट्रिय दिव्यांगजन दिवसावसरे दिव्यांगजनानां शक्तीकरणम् उद्दिश्य कार्यं कृतवद्भ्यः 33 संस्थाभ्यः जनेभ्यः च राष्ट्रियपुरस्कारान् प्रदद्यात्। दिव्यांगजन शक्तीकरण विभाग सामाजिक न्यायाधिकारिता मन्त्रालयेन आयोज्यमाने एतस्मिन् कार्यक्रमे राष्ट्रपतिः दिव्यांगजनानां जीवनं समृद्धं कर्तुं निर्मितानां 16 परिवर्तनकारी उपक्रमाणाम् अनावरणमपि कुर्यात्। अत्र कार्यक्रमे केन्द्रीय सामाजिक न्यायाधिकारिता मन्त्री डॉक्टर वीरेन्द्र कुमारः, सामाजिक न्यायाधिकारिता राज्यमन्त्री रामदास अठावलेः अथ BL वर्मा अपि उपस्थिताः भवेयुः। अवधेयं यत् प्रतिवर्षं दिसंबर मासस्य तृतीये दिनाङ्के दिव्यांगजन सशक्तीकरण विभागः दिव्यांगता क्षेत्रे असाधारण प्रतिबद्धताम् उपलब्धिं च प्रदर्शयितुं जनेभ्यः राज्य जनपद स्तरीयेभ्यः संघटनेभ्यः प्रशासनेतर संघटनेभ्यः च राष्ट्रिय पुरस्कारान् प्रददाति। एषः कार्यक्रमः न केवलं दिव्यांगजनानां संघर्षस्य सफलतायाः च उत्सवम् एव परिपालयति, प्रत्युत तेषां सशक्तीकरणाय समावेशनस्य समानतायाः च सन्देशमपि वर्णयति। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः अद्य प्रभृति दिसंबर मासस्य 7 दिनाङ्कं यावत् ओडिशा यात्रां कुर्यात्। असौ अद्य पंडित रघुनाथ मुर्मु इत्येतस्य नूतनायाः प्रतिमायाः अनावरणमपि कुर्यात्। श्वः अर्थात् 4 दिनाङ्के राष्ट्रपतिवर्या पुरीनगरे श्रीजगन्नाथमन्दिरे दर्शनं पूजनं च करिष्यति। तत्र पुरीनगरे एव असौ गोपबन्धु आयुर्वेद महाविद्यालयस्य 75तमे वर्षपूर्तिसमारोहे अपि सम्मिलिता भविष्यति। एतदनन्तरं राष्ट्रपतिवर्या पुरीनगरे ब्लू फ्लैग इत्यनेन प्रमाणिते समुद्रतटे नौसैन्यदिवससमारोहे अथ तदन्तर्वर्तिनि प्रदर्शनकार्यक्रमे अपि सम्मिलिता भविष्यति। तावत् 5मे दिनाङ्के सम्मिल्य राष्ट्रपतिवर्या तद्दिने एव भुवनेश्वरनगरे नूतनं न्यायिकन्यायालयपरिसरमपि उद्घाटयिष्यति। एवं हि 6 दिनाङ्के राष्ट्रपतिः उपरबेडा रायरंगपुर इत्यनयोः स्थानयोः छात्राभिः, शिक्षकैः, ग्रामवासिभिः च सह संवादं करिष्यति। यात्रायाः च अन्तिमे दिने अर्थात् एतस्य मासस्य 7 दिनाङ्के विभिन्न परियोजनानां शिलान्यासम् उद्घाटनं च करिष्यति असौ। प्रधानमन्त्री नरेंद्र मोदी अद्य चंडीगढ़ स्थलं गच्छेत्।
तत्र असौ नूतनं भारतीय न्याय संहिता, भारतीय नागरिक सुरक्षा संहिता, भारतीय साक्ष्याधिनियम इत्येतस्य आपराधिक विधित्रयस्य सफलं कार्यान्वयनम् उद्दिश्य राष्ट्राय समर्पयेत्। ध्येयं यत् देशे एतत् आपराधिकं विधित्रयम् ऐषमः जुलै मासस्य प्रथमे दिनाङ्के प्रवर्तितम् आसीत्। एतस्य विधित्रयस्य उद्देश्यं देशे न्यायव्यवस्था इतोपि अधिकं पारदर्शी कुशल समकालीन समाजस्य आवश्यकतानुगुणं भवेत् इति अस्ति। तावत् एतेषाम् आपराधिकविधीनां संकल्पना प्रधानमन्त्रिणः मोदी इत्येतस्य परामर्शं स्वीकृत्य समाचरिता आसीत्। एतस्य उद्देश्यम् औपनिवेशिककालस्य विधीनां निराकरणम् आसीत्, ये हि खलु स्वतन्त्रतायाः पश्चात् अपि प्रवर्तिताः आसन्। सममेव दण्डापेक्षया न्याये ध्यानमवधार्य न्यायिकप्रणाली परिवर्तनार्थमपि एतस्य विधित्रयस्य उद्देश्यम् अस्ति। संसदः शीतकालिके सत्रे प्रवर्तमानः गतिरोधः अद्य कदाचित् समाप्तः स्यात्। संभावना अस्ति यत् उभयोः सदनयोः अधुना प्रश्नकालः अपि प्रवर्तेत। प्रमुखेषु विषयेषु चर्चापुरस्सरं विधायिकार्याणि अपि पूर्णानि भवेयुः। तावत् सदनस्य कार्यसूच्यानुसारम् उभयत्र अपि अनेकानि महत्वाधायि विधेयकानि चर्चार्थं सूचीबद्धानि सन्ति। लोकसभायां बैंक विधि संशोधनपरम् अथ रेल संशोधनपरं विधेयकद्वयं विचाराय अभ्युपगमनाय च उपस्थाप्यते। वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या ऐषमः बैंक विधि संशोधन विधेयकं चर्चायै उपस्थापयेत्। विधेयकमाध्यमेन बैंक सम्बद्धाः पुरातनाः अधिनियमाः संशोधिताः भवेयुः। तत्रैव रेलमन्त्री अश्विनी वैष्णवः रेल संशोधन विधेयकं सदने चर्चायै उपस्थापयेत्। विधेयकमाध्यमेन रेलाधिनियमेषु संशोधनानि करिष्यन्ते। राज्यसभायामपि तेलक्षेत्रीयं भारतीय वायुयान सम्बद्धं विधेयकद्वयं चर्चायै उपस्थाप्यते। पेट्रोलियम प्राकृतिकेन्धन मन्त्री हरदीप सिंह पुरी तेलक्षेत्रेण सम्बद्धं विधेयकं सदने चर्चायै उपस्थापयेत्। तत्रैव नागरविमानन मन्त्री किंजरापु राममोहन नायडुः भारतीय वायुयान विधेयकं सदने उपस्थापयेत्। एतेन सर्वेण सह सदनयोः प्रमुखपत्राणि अपि प्रस्तुतानि भवेयुः। अद्य अन्ताराष्ट्रीय दिव्यांगजन दिवसः अस्ति। भारत प्रशासनेन दिव्यांगजनानां जीवनं सुगमं कर्तुम् अनेकाः योजनाः समारब्धाः सन्ति। तावत् सुगम्य भारताभियानद्वारा भारते सुगम्यता माध्यमेन दिव्यांगजनानां शक्तीकरणपरः प्रयासः विधीयमानः अस्ति। ध्येयं यत् सुगम्य भारताभियानं दिव्यांगजनेभ्यः मुक्तवातावरणं निर्मातुम् एकः सार्थकः उपक्रमः अस्ति। एतदनु दिव्यांगजनेभ्यः समानं वातावरणं निर्मातुं सुगम्य भारताभियानेन गतेषु 9 वर्षेषु उल्लेखनीया प्रगतिः कृता अस्ति। एतस्य अभियानस्य अन्तर्गतं 3 स्तम्भेषु प्रमुखतया कार्याणि समाचरितानि सन्ति। एतस्मिन् क्रमे कार्यालयेषु दिव्यांगजनेभ्यः सुगम्यं वातावरणं निर्मितम् अस्ति। अभियानस्य द्वितीयस्तम्भानुगुणं दिव्यांगजनेभ्यः परिवहनं सुगमं कर्तुम् अनेके पदक्षेपाः उत्थापितं गताः। तावत् सुगम्यताभियानस्य तृतीयः महत्वपूर्णः स्तम्भः अस्ति सूचना सञ्चार इति। दिव्यांगजनेभ्यः सूचनाः प्रापयितुं प्रशासनद्वारा अनेकैः कार्याचरणैः सममेव सुगम्य भारत ऐप् इति अनुप्रयोगस्य प्रारम्भः अपि कृतः अस्ति। उत्तरप्रदेश प्रशासनं विश्व दिव्यांग दिवसावसरे अद्य दिव्यांगता क्षेत्रे उत्कृष्ट प्रदर्शनं कृतेभ्यः जनेभ्यः पुरस्कारान् प्रदद्यात्। एतस्मिन् कार्यक्रमे मुख्यमंत्री योगी आदित्यनाथः अथ दिव्यांगजन सशक्तीकरण विभागस्य राज्यमंत्री नरेन्द्र कश्यपः मुख्यातिथित्वेन उपस्थास्यतः। एषः कार्यक्रमः लखनऊ नगरस्थे लोकभवन सभागारे आयोजितः स्यात्। कार्यक्रमस्य उद्देश्यं दिव्यांगजनानां शक्तीकरणम् अथ तेषां क्षमतानां समाजसमक्षं समानयनम् अस्ति इति। उपराष्ट्रपतिः जगदीप धनखड़ वर्यः एकदिवसीय यात्रायाम् अद्य मुम्बई महानगरे गच्छेत्।
स्वीय यात्रावधौ उपराष्ट्रपतिः मुम्बई स्थितस्य भारतीय कृषि अनुसंधान परिषदः केन्द्रीय कपास प्रौद्योगिकी अनुसंधान संस्थानस्य स्थापना दिवसस्य शताब्द समारोहे अथ ICAR इत्यस्य शताब्द स्तंभस्य उद्घाटन कार्यक्रमे मुख्यातिथित्वेन सहभागितां समाचरेत्। प्रयागराजे महाकुंभस्य भव्यम् आयोजनम् आगामि वर्षस्य जनवरी मासस्य 13 दिनाङ्कतः फेब्रुवरी मासस्य 26 दिनाङ्कं यावत् भविष्यति। एतस्मिन् क्रमे आगामि गतिविधीः आलक्ष्य प्रशासनाधिकारिणः अद्य प्रमुखम् उपवेशनं कुर्युः। महाकुंभ मेला क्षेत्रम् अस्थायिरूपेण नूतन जनपदत्वेन घोषितमस्ति इति विदितमेव। अथ मेलायोजनं दिव्यं भव्यं च कर्तुम् उत्तरप्रदेश प्रशासनं युद्धस्तरे सज्जता परं कार्यं समाचरति। विदेशवार्तायां बांग्लादेशे जायमानं हिंदू समुदाय विरुद्धं हिंसादिकृत्यम् आलक्ष्य निखिले अपि देशे आक्रोशः प्रवर्धमानः अस्ति। विभिन्न संघटनानि अद्य राजधान्यां नवदिल्ल्यां हिंदू समुदायं विरुध्य जायमान हिंसादिकृत्यम् अवरोद्धुं संयुक्तराष्ट्रकार्यालयात् बहिः विरोध प्रदर्शनं कुर्युः। उत्तरप्रदेशस्यापि अनेकेषु स्थलेषु प्रदर्शनं भवेत् इत्यपि अवधेयम्। सिंगापुरदेशे क्रीड्यमाना अस्ति विश्वचतुरंग चैंपियनशिप इति प्रतियोगिता। एतस्यां प्रतियोगितायां भारतीयस्य डी गुकेशस्य अथ चीन देशस्य डिंग लिरेन इत्येतयोः मध्ये सप्तमक्रमिकस्पर्धा अद्य क्रीडिष्यते। तावत् खेलितेषु 6 चक्रेषु क्रीडनानन्तरं क्रीडकद्वयमपि समानाङ्के वर्तेते। यः खलु स्पर्धायां 7.5 अंकान् समर्जयेत् सः एव भवेत् विश्वविजेता इति अवधेयम्। एतद् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।